नमः संस्कृताय। प्रिय संस्कृत मित्राणि, संस्कृत सेवा में आप सभी का स्वागत है। वाचन वीडियो शिवराज विजयः प्रथमः सर्गः। विष्णोर्माया भगवती यया सम्मोहितं जगत् हिंस्रः स्वपापेन विहिंसितः खलः साधुः समत्वेन भयाद् विमुच्यते। अरुण एष प्रकाशः पूर्वस्यां भगवतो मरीचिमालिनः एष भगवान् मणिराकाशमण्डलस्य चक्रवर्ती खेचरचक्रस्य कुण्डलमाखण्डलदिशः दीपको ब्रह्माण्डभाण्डस्य प्रेयान् पुण्डरीकपटलस्य शोकविमोकः कोकलोकस्य अवलम्बो रोलकदम्बस्य सूत्रधारः सर्वव्यवहारस्य इनश्च दिनस्य अयम् एव अहोरात्रं जनयति अयमेव वत्सरं द्वादशसु विभनक्ति अयमेव कारणं शरणां ऋतूनाम् एष एवाङ्गीकरोति उत्तरं दक्षिणं चायनम् एनेनैव सम्पादिता युगवेदाः एनेनैव कृताः कल्पभेदाः एनमेव आश्रित्य भवति परमेष्ठिनः परार्धसंख्या असावेव चरकर्ति बर्भर्ति जर्हर्ति च जगत् वेदाः एतस्यैव वन्दिनः गायत्री अमुमेव गायति ब्रह्मनिष्ठा ब्राह्मणा अमुमेव अहरअः उपतिष्ठन्ते धन्य एष कुलमूलं श्रीरामचन्द्रस्य प्रणम्य एष विश्वेशामि इति उद्देश्यन्तं भास्वन्तं प्रणमन् निजपर्णकुटीरात् निश्चक्रां कश्चित् गुरुसेवन पटुः विप्रवटुः अहो चिररात्राय सुप्तोऽहं स्वप्नजालपरतन्त्रेणैव महान् पुण्यमयः समयो अतिवाहितः सन्ध्योपासनसमयो अस्मद्गुरुचरणानां तत्सपदि अवचिनोमि कुसुमानि इति चिन्तयन् कदलीदलम् एकम् आकुञ्च्य तृणशकलैः सन्धाय पुटकं विधाय पुष्पावचयं कर्तुमारेभे बटुरसौ आकृत्या सुन्दरः वर्णेन गौरः जटाभिर्ब्रह्मचारी वयसा षोडशवर्षदेशीयः कम्बुकण्ठः आयतललाटः सुबाहुर्विशाललोचनश्चासीत् कदलीदलकुञ्जायितस्य एतत्कुटीरस्य समन्तात् पुष्पवाटिका पूर्वतः परं पवित्रपानीयं परसहस्रपुण्डरीकपटल परिलसितं पदत्रिकुलकूजितपूजितपयः पूरितं सर आसीत् दक्षिणतः च एको निर्झरझरझर ध्वनितदिगन्तरः फलपटलास्वादचपलितचञ्चुपतङ्गकुलाक्रमणाधिकविरतशाखसाखिसमूहः व्याप्तः सुन्दरगन्धरः पर्वतखण्ड आसीत् यावदेष ब्रह्मचारी बटुरलिपुञ्जमुद्धूय कुसुमकोरकान् अभिचुनोति तावत् तस्यैव सतीर्थो अपरः तत्समानवायवाः कस्तूरिकारेणुरोषित इव श्यामः चन्दनचर्चितभालः कर्पूरागुरुक्षोदच्छुरितवक्षो बाहुदण्डः सुगन्धपटलैरुन्निद्रयन्निद्र इव सुगन्धपटलैरुन्निद्रयन्निव निद्रा मन्थराणि कोरकनिकोरम्बकान्तराल सुप्तानि मिलिन्दिवृन्दानि झटिति समुपसत्य निवारयन् गौरवटुम् इव अवादीत् अलम्भोऽलं मयैव पूर्वम् अवचितानि कुसुमानि त्वं तु चिरं रात्रौ अजागरीः इति क्षिप्रं नोत्थापितः गुरुचरणा अत्र तडागतटे सन्ध्यामुपासते संस्थापिता मया निखिला सामग्री तेषां समीपे यां च सप्तवर्षकल्पां यावनत्राशेन निःशब्दं रुदतीं परमसुन्दरीं कलितमानो देहाम् इव सरस्वती सान्त्वयन् मरन्दमधुरा अपः पाययन् कन्दखण्डानि भोजयन् त्वं त्रिया माया
याम त्रयम् अनैषीः सेयमधुना स्वपिति उद्बुद्ध्य च पुनस्तथैव रोदिष्यति तत्परिमार्गणीयान् एतस्याः पितरौ गृहं च इति संसृत्य उष्णं निःश्वस्य यावत् सोऽपि किञ्चित् वक्तुम् एष तावद् अकस्मात् पर्वतशिखरे निपपात् उभयोर्दृष्टिः। तस्मिन् पर्वते आसीदेको महान् कन्दरः तस्मिन्नेव महामुनिरेकः समाधौ तिष्ठति स्म। कदा सा समाधिम् अङ्गीकृतवान् इति कोऽपि न वेत्ति। ग्रामीणग्रामाः समागत्य मध्ये मध्ये तं पूजयन्ति प्रणमन्ति स्तुवन्ति च। तं केचित् कपिल इति अपरे लोमश इति इतरे जयगीषभ्य इति अन्ये च मार्कण्डेय इति विश्वसन्ति स्म। सा एव अयम् अधुना शिखरात् अवतरन् ब्रह्मचारिवटुभ्याम् अदर्शि। अहो प्रबुद्धो मुनिः इत एवागच्छति इति एवागच्छति सत्कार्योऽयम् इति तौ सम्भ्रान्तौ बभूवतुः। अथ समापित संध्यावन्दनादिक्रिये समायाते गुरौ तदाज्ञया नित्यनियमसम्पादनाय प्रयाते गौरवटौ। छात्रगणसहकारेण प्रस्तुतासु च स्वागतसामग्रीषु इति आगम्यतां सनाथ्यताम् एष आश्रमः इति सप्रणामम् अभिगम्य वदत्सु निखिलेषु। योगीराज आगत्य तन्निर्दिष्टकाष्ठपीठं भास्वा निबोधयगिरिम् आरुरोह उपाविशच्च। तस्मिन् पूज्यमाने योगिराज उत्थित इति आयात इति च आकर्ण्यकर्ण्यपरम्परया बहवो जनाः परितः स्थिताः। सुगठितं शरीरं शान्द्रां जटां विशालानि अङ्गानि अङ्गारप्रतिमे नयने मधुरां गम्भीरां च वाचं वर्णयन्तश्च किता इव सञ्जाताः। अथ योगिराजं सम्पूज्य यावत् ईहितं किमपि आलापितुं तावत् कुटीरात् अश्रूयत् तस्या एव बालिकायाः सकुनरोदनम्। ततः किम् इति कुत इति केयमिति कथमिति पृच्छापरवशे योगिराजे ब्रह्मचारिगुरुणा बालिकां सान्त्वयितुं श्यामवटुम् आदिश्य कथितं। भगवन् श्रूयतां यदि कौतूहलं यः सम्पादितसायन्तनकृत्ये अत्रैव कुशास्तरणम् अधिष्ठिते मयि परितः समासीनेषु छात्रवर्गेषु धीरसमीरस्पर्शेन मन्दमान्दोल्यमानासु व्रततिषु समुदिते यामिनी कामिनी चन्दनबिन्दव इव इन्दौ कौमुदी कपटेन सुधाधाराम् इव वर्षति गगने। अस्मन्नीति वार्तां शुश्रूषुष इव मौनमाकलयत्सु पदकुलेषु कैरौ विकासहर्षप्रकाशमुखरेषु चञ्चरीकेषु स्पष्टाक्षरं कम्पमाननिःश्वासं श्लथत्कण्ठं घरघरितस्वनं चेत्कारमात्रं दीनतामयम् अत्यवधानसभ्यत्वाद् अनुमितदविष्ठितम्। क्रन्द्रम् अस्रौषम् तत्क्षणमेव च कुत इदं किमिदमिति दृश्यतां ज्ञायताम् इत्यादिश्च छात्रेषु विशिष्टेषु क्षणानन्तरं छात्रेणैकेन भयभीता सवेगम् अत्युष्णं दीर्घं निःश्वसति मृगीव व्याघ्राता अघ्राता अश्रुप्रवाहैः स्नाता स्वपथुः कन्यकैका अंके निधाय समानीता चिरान् अन्वेषेण अपि च तस्याः सहचरो वना प्राप्तः। तां चाचन्द्रकलेव निर्मितां नवनीतेनेव रचितां मृणालगौरीं कुन्दकोरकाकृतिं सक्षोभं रुदितीम् अवलोक्यास्माभिः अपि न पारितुं निरोद्धुं नयन बाष्पाणि। अथ कन्यके मा भयशीः पुत्र त्वां मातुः समीपे प्रापयिष्यामः।
दुहितः खेदं मा वह भगवती भुङ्क्ष्व किञ्चित् पिबपयः एते तव भ्रातरः यत् कथयिष्यसि तदेव करिष्यामः मा स्म रोदनैः प्राणान् संशयपदवीम् आरोपयः मा स्म कोमलमिदं शरीरं शोकज्वालावलीढं कारशीः इति सहस्राबोधनेन कथमपि सम्बुद्धा किञ्चित् दुग्धं पीतवती ततश्च मया क्रोधे उपवेश्य बालिके कथय क्वते पितरौ कथम एतस्मिन् आश्रम प्रान्ते समायाता किं ते कष्टं कथम अरोधीः किं वाञ्छसि किं कुर्मः इति पृष्टा मुग्धतया अपरिकलितवाक्पाटवा भयेन विशिथिलवचनविन्यासा लज्जया अतिमन्दस्वरा शोकेन रुद्धकण्ठा चकितचकितेव कथमपि अबोधयत् अस्मान् यद् एषा अस्मिन्नेदीयस्य ग्रामे वसतः कस्यापि ब्राह्मणस्य तनयास्ति एनां च सुन्दरीम् आकलय्य कोऽपि यवनतनयो नदीतटात् मातुः हस्तात् आच्छिद्य क्रन्दतीं नीत्वापससार ततः कश्चित् अध्वानमतिक्रम्य यावत्सिधेनुकां सन्दर्श्य विभीषिकया स्याः क्रन्दनकोलाहलं शमयितुम् इयेष तावद् अकस्मात् कोऽपि कालकम्बल इव भल्लूको वनान्तात् उपजगाम दृष्ट्वैव यवनतनयोऽसौ तत्रैव त्यक्त्वा कन्यकामिमां शाल्मलितरुम् एकम् आरुरोह विप्रतनया चेयं पलाशश्रेण्यां प्रविश्य गुणाक्षरन्यायेन इति इत एव समायाता यावत् भयेन पुनः रोदितुम् आरब्धवती तावत् अस्मच्छात्रेणैवानीते इति तदा कर्णिकोपज्वाला ज्वलित इव योगी प्रोवाच विक्रमराज्येऽपि कथम एष पातकमयो दुराचाराणाम् उपद्रवः ततः स उवाच महात्मन् क्वाधुना विक्रमराज्यं वीरविक्रमस्य तु भारतभुरं विरहय्य गतस्य वर्षाणां 17 शतकानि व्यतीतानि क्वाधुना मंदिरे मंदिरे जय जय ध्वनिः क्वा सम्प्रति तीर्थे तीर्थे घण्टानादः क्वाद्यापि मठे मठे वेदघोषः अद्य हि वेदा विच्छिद्य वीथिषु विक्षिप्यन्ते धर्मशास्त्राणि उद्धूय धूमध्वजे स्मायन्ते पुराणानि पिष्ट्वा पानेषु पात्यन्ते भाष्याणि भ्रंसयित्वा भ्राष्ट्रेषु भर्ज्यन्ते क्वचिन्मन्दिराणि भिद्यन्ते क्वचित् तुलसीवनानि छिद्यन्ते क्वचिद्दारा अपह्रियन्ते क्वचिद्धनानि लुठ्यन्ते क्वचिदार्द्रनादाः क्वचिद्रुधिरधाराः क्वचिदग्निदाहः क्वचिद्ग्रहनिपातः इत्येव श्रूयते अवलोक्यते च परितः तदा कर्णदुःखितः चकितश्च योगीराज उवाच कथम एतत् य एव पर्वतीयांसकान् विरजित्य महता जयघोषेण स्वराजधानीम् आयातः श्रीमान् आदित्यपदलाञ्छनो वीरविक्रमः अद्यापि तद्विजयपताका मम चक्षुषोर अग्रत इव समुद्धूयन्ते अधुनापि तेषां पटः गोमुखादीन्निनादः कर्णसस्कुलिं पूरयतीव तत्कथमद्य वर्षाणां 17 शतकानि व्यतीतानि इति ततः सर्वेषु स्तब्धेषु चकितेषु च ब्रह्मचारी गुरुणा प्रणम्य कथितम् भगवन्बद्धसिद्धासनैर्निरुद्धनिःश्वासैः प्रबोधितकुण्डलनीकैः विजितदशेन्द्रियैः अनाहतनादतन्तुम् अवलम्ब्याज्ञाचक्रं संस्पृश्य चन्द्रमण्डलं भित्त्वा तेजः पुञ्जम् अभिगणय्य सहस्रदलकमलस्यान्तः प्रविश्य परमात्मानं साक्षात्कृत्य तत्रैव रममाणैः मृत्युञ्जयैः आनन्दमात्रस्वरूपैः ध्यानावस्थितैः भवादशैः न ज्ञायते कालवेगः
तस्मिन् समये ये पुरुषाः अवलोकिताः तेषां पञ्चाशत्तमो पुरुषो नावलोक्यते। अद्यनतान् स्रोतांसि नदीनां न संस्था नगराणां न सा आकृतिर्गिरीणां न सा सान्द्रता विपिनानां किमधिकं कथयामो भारतवर्षमधुना अन्यादृशमिव सम्पन्नमस्ति। इदमाकर्ण्य किञ्चित् स्मृत्वेव परितो अवलोक्य योगी च जगात्। सत्यं न लक्षितो मया समय वेगः यौधष्ठिरे समये कलितसमाधिरहं वैक्रमसमये उदस्थां पुनश्च वैक्रमसमये समाधिमाकलय्य अस्मिन् दुराचारसमये अहम् उत्थितोऽस्मि। अहं पुनर्गत्वा समाधिमेव कलयिष्यामि। किन्तु तावत् संक्षिप्य कथ्यतां कादशा भारतवर्षस्येति। तत् संश्रुत्य भारतवर्षीय दशा संस्मरण संजात शोको हृदयस्थ प्रसाद संभारोद्गिरण श्रमेण एवातिमन्थरेण स्वरेण मास्मद्धर्मध्वंसन घोषणैः योगीराजस्य धर्मं धैर्यम् अवधीरय इति कण्ठं रुन्धतो वाष्पान् विगणय्य नेत्रे प्रमज्य उष्णं निःश्वस्य कातराभ्याम् इव नयनाभ्यां परितो अवलोक्य ब्रह्मचारी गुरुः प्रवक्तुम् आरभत। भगवन् दम्भोलिघटतायं रसना या दारुणदानवो दन्तोदीर्णैर्न दीर्यते लोहसारमयं हृदयं यत् संस्मृत्य यावनान् परसहस्रान् दुराचारान् शतधा नाभिद्यते भस्मसाच्च न भवति धिगस्मान् यद्यापि जीवामः स्वसिमः विचरामः। आत्मन आर्यवंश्याश्चाभिमन्यामहे। उपक्रमुम् उमाकर्ण्य अवलोक्य च मुनिर्विमनायमानं हरिद्राद्रवक्षालितम् इव वदनं निपतद्वारिबिन्दुनी नयने अंचितरोमकञ्चुकं शरीरं कम्पमानमधरं भज्यमानं च स्वरम् अवागच्छत्। सकलानर्थमयः सकलवञ्चनामयः सकलपापमयः सकल उपद्रवमयश्चायं व्रतान्तः इति। अतएव तत् स्मरणमात्रेणापि खिद्यते एष हृदये तन्ना अहमेनं निरर्थं जिग्लापयिष्यामि न वाचिकेदयिष्यामि इति च विचिन्त्य मुने विलक्षणोऽयं भगवान् सकलकलाकलापकालनः सकलकालनः करालः कालः। स एव कदाचित् पयः पूरितानि अकूपारतलानि मरुकरोति सिंहव्याघ्रभल्लूकगण्डकफेरुसहस्रव्याप्तानि अरण्यानि जनपदी करोति। मन्दिरप्रासादे हर्मशृङ्गाटक चत्वरोद्यान तडागगोष्ठमयानि नगराणि च काननी करोति। निरीक्षतां कदाचिदस्मिन्नेव भारते वर्षे अयाजूकैराजसूयादयज्ञाव्ययाजिषत्। कदाचिद्यैव वर्षवाता आतप हिमसहानि तपांसि अतापशत्। सम्प्रदतुम्लेक्षैर्गावो हन्यन्ते वेदा विदीर्यन्ते स्मृतयः स्मद्यन्ते मन्दिराणि मन्दूरीक्रियन्ते सत्यापात्यन्ते सन्तश्च सन्ताप्यन्ते। सर्वम् एतन्माहात्म्यं तस्यैव महाकालस्येति। कथं धीरधौर्येऽपि धैर्यं विधुरयसि शान्तिमाकलय्य अथ संक्षेपेण कथय राजवृत्तान्तं। न जाने किमित्यनावश्यकमपि शुश्रूषते मे हृदयम् इति कथयित्वा तूष्णीम् अवतस्थे। अथ स मुनिः भगवन् धैर्येण प्रसादेन प्रतापेन तेजसा वीर्येण विक्रमेण शान्त्या श्रिया सौख्येन धर्मेण विद्यया च सममेव परलोकं सनाथितवती तत्र भवति वीरविक्रमादित्ये। शनैः पारस्परिक विरोध विशिथिलीकृत स्नेह बंधनेषु राजसु भामिनी भूभंग परिभूरिभाव प्रभाव पराभूत वैभवेषु भटेषु स्वार्थ चिंता संतान वितानैकताने स्वमात्यवर्गेषु प्रशंसा मात्र प्रियेषु प्रभुषु इंद्रस्त्वं वरुणस्त्वं कुबेरस्त्वं इति
वर्णनामात्र सक्तेषु बुधजनेषु कश्चन गजनी स्थाने निवासी महामदो यवनः ससेनः प्राविशत् भारते वर्षे। स च प्रजाविलुण्ठ्य मन्दिराणि निपात्य प्रतिमा विभिद्य पश्चातान् जनांश्च दासीकृत्य शतश उष्ट्रेषु रत्नानि आरोप्य स्वदेशम् अनैसीत्। एवं स ज्ञातस्वादः पौनः पुण्येन 12 वारमागत्य भारतम् अलुलुण्ठत्। तस्मिन्नेव च स्वसंरम्भे एकदा गुर्जरदेश चोडायितं सोमनाथतीर्थमपि धूलीचकार। अद्य तु तत्तीर्थस्य नामापि केनापि न स्मर्यते, परं तत्समये तु लोकोत्तरं तस्य वैभवम् आसीत्। तत्र हि महार्ह वैदूर्यपद्मरागमाणिक्यमुक्ताफलादिजटितानि कपाटानि स्तम्भानि गृहावग्रहणीः भित्तिः बल्भिः विटङ्कानि च निर्मथ्य रत्ननिचयम् आदाय शतद्वयम् असुवर्णशङ्खलावलम्बिनीं चञ्चच्चाकचक्य चकृति कृतावलोचकलोचननिचयां महाघण्टां प्रसह्य संगृह्य महादेवमूर्तावपि गदाम् उदतुतुलत्। अथ वीरगृहीतमखिलं वित्तं परायता आर्यसेनाः बन्दीकृता वयं सञ्चितमलं यशः इतोऽपि न साम्यते। क्रोधश्चेत् अस्मान् ताडय मारय छिन्द भिन्दिपातय मज्जय खण्डय कर्तय ज्वलयः। किन्तु त्यज इमां किञ्चित् करीं जडां महादेव प्रतिमां। यद्येवं न स्वीकरोषि तद् गृहाण अस्मत् ततो अन्यदपि सुवर्णकोटिद्वयं त्रायस्वमयिनां भगवन्मूर्तिं स्प्राक्षीः इति साम्रेडं कथयत्सु रुदत्सु पतत्सु विलुण्ठत्सु प्रणमत्सु च पूजकवर्गेषु नाहं मूर्तिविक्रीणामि किन्तु भिनद्मि इति संगर्ज्य जनतायाः हाहाकारकलकलम् आकर्णयन् घोरगदया मूर्तिम् अतुत्रुटत्। गदापातसमकालमेव अनेकार्बुदपद्ममुद्रामूल्यानि रत्नानि मूर्तिमध्यात् उच्छरितानि परितो अवाकीर्यन्त। स च दग्धमुखः तानि रत्नानि मूर्तिखण्डानि च क्रमेलकपृष्ठे स्वारोप्य सिन्धुनदम् उत्तीर्य स्वकीयां विजयध्वजिनीं गजनीं नाम राजधानीं प्राविशत्। अथ कालक्रमेण 87त्युत्तरसहस्रतमे वैक्रमाब्दे सशोकं सकष्टं च प्राणांस्त्यक्तवती महामदे। घोरदेशवासी कश्चित् सहाबुद्दीन नामा प्रथमं गजनीदेशमाक्रम्य महामदकुलं धर्मराजलोकाध्वन्यध्वनीनं विधाय सर्वाः प्रजाश्च पशुमारं मारयित्वा तद्रुधिरार्द्रमदा घोरदेशे बहून् गृहान् निर्माय चतुरङ्गिण्या अङ्किन्या भारतवर्षं प्रविश्य शीतलशोणितान् अप्ययसन्। 50 दिल्लीम् अवस्यां बभूव। ततो दिल्लीश्वरं पृथ्वीराजं कान्यकुब्जेश्वरं जयचन्द्रं च पारस्परिकविरोधज्वरग्रस्तं विस्मृतराजनीतिं भारतवर्षदुर्भाग्यायमाणम् आकलय्य अनायासेनोभावपि विशस्य वाराणसीपर्यन्तम् अखण्डं मण्डलम् अकण्टकम् कीटकीटं महारत्नमिव महाराज्यम् अङ्गीचकार। तेन वाराणस्यामपि बहवो स्थगिर्यः प्रचिताः। रिङ्गतरङ्गभङ्गा गङ्गापि शोणितशोणा शोणीकृताः। परसहस्राणि च देवमन्दिराणि भूमिसात्कृतानि। स एव प्राधान्येन भारते यावन् राज्याङ्कुरारोपकोऽभूत् तस्यैव च कश्चित् कृतदासः
कुतुबुद्दीन नामा प्रथम भारत सम्राट संजातः। तमारभ्याध्यावधि राक्षसा एव राज्यम् अकारशुः दानवा एव च दीनानदीदलन्। अभूत केवलम् अकबरशाह नामा यद्यपि गुणशत्रु भारतवर्षस्य तथापि शान्तिप्रियो विद्वत्प्रियश्च। अस्यैव प्रपौत्रो मूर्तिमदिव कलियुगम् मूर्तिमदिव कलियुगं गृहीत विग्रह इव चाधर्मः। आलमगिरोपाधिधारी औरंगजेबः सम्प्रति दिल्ली वल्लभतां कलंकयति। अस्यैव पताकाः केकयेषु मत्स्येषु मगधेषु अंगेषु बंगेषु कलिंगेषु चादोधूयन्ते। केवलं दक्षिणदेशे अधुनाप्यस्य परिपूर्णो नाधिकारः संवृत्तः। दक्षिणदेशो हि पर्वतबहुलोऽस्ति अरण्यानि संकुलश्चास्तीति। चिरोद्योगेनापि नायम् असकन् महाराष्ट्रकेसरिणो हस्तयितुं। साम्प्रतमस्यैवात्मीयो दक्षिणदेशशासकत्वेन शास्त्रीखान् नामा प्रेष्यत इति श्रूयते। महाराष्ट्रदेशरत्नं यवनशोणितपिपासा कुलकृपाणः वीरता सीमन्तिनी सीमन्तसुन्दरसान्द्रसिन्दूर दान देदीप्यमान दोर्दण्डः। मुकुटमणिर्महाराष्ट्राणां भूषणं भटानां निधिर्नेतीनां कुलभवनं कौशलानां पारावारः परमोत्साहानां कश्चन प्रातः स्मरणीयः। स्वधर्माग्रहग्रहिलः शिव इव धृतावतारः शिववीराश्चास्मिन् पुण्यनगरान्नेदीयस्येव सिंहदुर्गे ससेनो निवसति। विजयपुराधीश्वरेण साम्प्रतमस्य प्रबुद्धं वैरं कार्यं वा साधयेयं देहं वा पातीयेयम् इत्यस्य सारगर्भा महती प्रतिज्ञा सतीनां सतां त्रैवर्णिकस्य आर्यकुलस्य धर्मस्य भारतवर्षस्य च आशा सन्तानवितानस्यायम् एव आश्रयः। इयमेव वर्तमाना दशा भारतवर्षस्य किमधिकं विनिवेदयामो योगबलावगत सकलगोप्यतं वृत्तान्तेषु योगिराजेषु इति कथयित्वा विरराम। तदा कर्णविविधभावभङ्गभासुरवदनो योगिराजो मुनिराजं तत्सहचरांश्च निपुणं निरीक्ष्य तेषाम् अपि शिववीरान्तरङ्गताम् अङ्गीकृत्य मुनिवेशव्याजेन स्वधर्मरक्षावृत्तिनश्चोरीकृत्य विजयतां शिववीरः सिद्धयन्तु भवतां मनोरथाः इति मन्दं व्याहारशीत। अथ किमपि प्रपक्षिसामि इति शनैः अभिधाय बद्धकरसम्पुटे सोत्कण्ठे जटिलमुनौ अवगतं यवनयुद्धे विजय एव दैवात् आपद्ग्रस्तोऽपि च सखिसाहाय्येनात्मानमुद्धरिष्यति इति समभाणीत्। मुनिश्च गृहीतमिति उदीर्य पुनः किञ्चित् विचार्यैव स्मृत्येव च दीर्घमुष्णं निःश्वस्य रुरुद्धमानैरपि किञ्चित् उद्गतैर्बाष्पबिन्दुभिः आकुलनयनो भगवन् प्रायो दुर्लभो युष्माद्रक्षाणां साक्षात्कार इत्यपरा विपक्षाच्छादयति माम् इति निवेदित स च आम् उदीकृत्य जीवति सा सुखेनैवास्ते इत्युदतीतरत्। अथ तं कदा द्रक्ष्यामि इति पुनः पृष्टवती। तद्विवाहसमये द्रक्ष्यसि इत्यभिधाय बहूनि सान्त्वनावचनानि च गम्भीरस्वरेण उक्त्वा सपदि उपत्यकां गण्डशैलान् आदित्यकां चारुह्य पुनस्तस्मिन्नेव पर्वतकन्दरे तपस्तप्तुं जगाम। ततः शनैः निर्यातेष्वपरिचितजनेषु संवृत्ते च निर्मक्षिके मुनिगौरवटुम् आहु विजयपुराधीशाज्ञया शिववीरेण सह योद्धुं ससेनं
प्रस्थितस्य अफजलखानस्य विषये यावत् किमपि प्रष्टुम् इयेष तावद् पादचारध्वनिमिव कस्याप्यश्रौषीत् तमवधार्य अनन्यमनस्के इव मुनौ गौरवटुरपि तेनैव ध्वनिना करणयोराकृष्ट इव समुत्थाय निपुणं परितो निरीक्ष्य पर्यटय्य कोऽयम् इति साम्रेणं व्याहृत्य कमप्यनवलोक्य पुनर्निवृत्तमन्दे मन्ये मार्जारः कोऽपि इति मन्दं गुरुवे निवेद्य पुनस्तथैव उपविवेश मुनिश्च मास्म कश्चित् इतरः श्रौषीत् इति सशङ्कः क्षणं विरम्य पुनरुपन्यस्तुमारेभे वत्सगौरसिंह आमत्यन्तं तुष्यामि त्वयि यत्त्वम् एकाकी अपजलखानस्य तेन स्वान्तेन दाशीकृतान् पञ्चब्राह्मणतनयान् मोचयित्वा आनीतवानासीति कथं न भवेरीदृशः कुलम् एव ईदृशं राजपुत्रदेशीयक्षत्रियाणां तावत् पुनः अश्रूयत मर्मरः पादक्षेपश्च ततो विरम्य मुनिः स्वयमुत्थाय प्रोच्चं शिलापीठम् एकम् आरुह्य निपुणतया पलुतः पश्यन्नपि कारणं किमपि नावलोकयामास चरणाक्षेपशब्दस्य अतः पुनः एकतानेन निपुणं रेक्षमाणेन गौरसिंहेन दृष्टं यत् कुटीरनिकटस्थ निष्कुटक कदलीकूटे वृत्रास्तरवोऽतितरां कंपन्ते इति तदेव संशयस्थानमित्यङ्गुल्या निर्दिश्य कुटीरबलिके गोपयित्वा स्थापितानाम् असीनाम् एकमाकृष्य रिक्तहस्तेनैव मुनिना पृष्ठतो अनुगम्यमानः कपोलतल विलम्बमानान् चक्षुश्चुम्बिनः कुटिलकचान् वामकराङ्गुलिभिः अपसारयन् मुनिवेशोऽपि किञ्चित् कोपकषायितनयनः कृपाणो महादेवम् आरिराधयिषुः तपस्विवेशो अर्जुन इव शान्तवीरसद्वयस्नातः सपदि समागतवान् तन्निकटे अपश्यच्च लताप्रतानवितान् वेष्टितरम्भास्तम्भ तृतयस्य मध्ये नीलवस्त्रखण्डवेष्टितमूर्धानं हरितकञ्चुकम् श्यामवसनानत्थ कटितटकर्बुराधोवसनम् काकासनेनोपविष्टं रम्भालबाललग्नाधोमुख खड्गत्सरुण्यस्त विपर्यस्तहस्तयुगलं लशुनगन्धभिः निःश्वासैः कदलीकिसलयानि मलिनयन्तं नवाङ्कुरितश्मश्रुक्षेणिक्षलेन कन्यकापहरणपङ्ककलङ्ककलङ्किताननम् विंशतिवर्षकल्पं यवनयुवकं ततः परस्परं चाक्षुषे सम्पन्ने दृष्टो अहमिति निश्चित्य उत्प्लुत्य कोशात् कृपाणमाकृष्य युत्सुः सोऽपि सम्मुखम् अवतस्थे ततस्तयोरेवं सञ्जाताः परस्परमालापाः गौरसिंहः कुतो रे यवनकुलकलङ्का यवनयुवकः आह वयमपि कुत इति प्रष्टव्याः भारतीयकन्दरीकन्दरेष्वपि वयं विचरामः शङ्गलाङ्गूलविहीनानां हिन्दुपद्व्यवहार्याणां च युष्माद्वृक्षाणां पशूनाम् आखेटक्रीडया रमामहे गौरसिंहः सक्रोधं विहस्य वयमपि तु स्वाङ्कागतसत्त्ववृत्तयः स्वस्य गणा अत्रैव निवसामः ततः सुप्रभातमद्य स्वयमेव त्वं दीर्घदावदहने पतङ्गायितोऽसि यवनयुवकः अरे रे वाचाल यो रात्रौ युष्मत्कुटीरे दुरतिं समायातां ब्राह्मणतनयां सपदि प्रयच्छथ तत्कदाचिद्दयया जीवितोऽपि त्यजेयम् अन्यथा मदसि भुजङ्गिन्या दंष्टाः क्षणात् कथावशेषाः संवर्त्स्यथ
कलकलम् एतम् आकर्ण्य श्यामवटुरपि कन्यासमीपात् उत्थाय दृष्ट्वा च हन्तुमेतं यवनवराकं पर्याप्तोऽयं गौरसिंह इति मास्म गमदन्योऽपि कश्चित् कन्यकाम् अपजिहीर्षुरिति वलिकादेकं विकटखड्गमाकृष्य सरौ गृहीत्वा कन्यकां रक्षन् तदध्युषितकुटीरनिकट एव तस्थौ गौरसिंहस्तु कुटीरान्तः कन्यकास्ति सा च यवनवधव्यसनिनी मयि जीवति न शक्या द्रष्टुमपि किं नाम स्प्रष्टुं तद्यावत् तव कवोष्णशोणिततृषित इव चन्द्रहासो न चलति तावत् कूर्दनं वा उत्फालं वा यच्चिकीर्षै तद्विधेहि इत्युक्त्वा व्यालीढमर्यादया सज्जः समतिष्ठत ततो गौरसिंहः दक्षिणान् वामांश्च परश्चतान् कृपाणमार्गान् अङ्गीकृतवतः दिनकरकरस्पर्श चतुर्गुणीकृत चाकचक्यैः चञ्चन्द्रहास चमत्कारैश्चक्षुंसि मुष्णतः यवनयुवक हतकस्य केनाप्यनुपलक्षितोद्योगः कस्मादेव स्वासिना कलितक्लेदसञ्जातस्वेदजलजालं विशथिलकचकुलमालं भग्नभ्रूभयानकबालं शिरश्चिच्छेद अथ मुनिरपि दाढीं कुसुमास्तरणां तरणाच्छन्नायाम् इव गाढरुधिरदिग्धायां ज्वलदङ्गारचितायां चितायाम् इव वसुधायां शयानं वियुज्यमान् भारतभुवम् आलिङ्गन्तम् इव निर्जीवी भवदङ्गबन्धचालनपरं शोणितसङ्घातव्याजेनान्तः स्थितरजोराशिमिवोद्गिरन्तं कलितसायन्तं घनाडम्बर विभ्रमम् सतत ताम्रचूडाभक्षण पातकेनेव ताम्रीकृतं छिन्नकन्धरं यवनहतकम् अवलोक्य सहर्षं ससाधुवादं सरोमोद्गमं च गौरसिंहम् आश्लिष्य भ्रूभङ्गमात्राज्ञप्तेन भृत्ये मृतककञ्चुककटिबन्धोष्णीशादिकम् अन्विष्यानीतं पत्रमेकमादाय शगडः स्वकुटीरं प्रविवेश इति। नमः संस्कृताय।